अस्मिन् चलच्चित्रे वयं समाश्रयण नाम पंचसंस्कारयुक्ता दीक्षाविधि विस्तरेण द्रक्ष्यामः। श्रीवैष्णव संप्रदाये अस्य किमर्थम् आवश्यकता अस्ति, अस्य वास्तविकः अर्थः कः, तथा च कथम् एषः जीवात्मनः जीवने महान्तं परिवर्तनं जनयति इति वयं शास्त्रप्रमाणैः सह अवगमिष्यामः। पंच इत्युक्ते पंच संख्या। संस्कारः इत्युक्ते धार्मिकविधयः यः आध्यात्मिकयोग्यता ददाति। ते पंच संस्काराः अस्मभ्यं विशिष्टाम् अर्हतां प्रयच्छन्ति। वैदिककालात् आरभ्य पांचरात्रागमेषु इतिहासेषु पुराणेषु च अस्य उल्लेखः अस्ति। शास्त्राणि एवं स्पष्टं घोषयन्ति। तापः पुण्ड्रस्तथा नाम मंत्रो यागश्च पंचमः। अमी पंचैते संस्काराय परमप्राप्ति हेतवः। तापः पुण्ड्रः नाम मंत्रः यागः च एते पंच संस्काराः एव परमपद प्राप्ते श्रीवैकुण्ठाय हेतवः भवन्ति। यदा पुरुषस्त्रियोः मध्ये विवाहः सम्पद्यते तदा तस्य चिह्नत्वेन स्त्री कानिचित् आभूषणानि धरति, पुरुषश्च कानिचित् चिह्नानि धारयति। वस्त्रधारणशैली परिवर्तते, यज्ञोपवीतं च परिवर्तते। एतानि सर्वाणि चिह्नानि अधुना विवाहः जातः इति प्रकटयन्ति। तथैव यदि अहं श्रीमन्नारायण प्राप्तुम् इच्छामि, यदि अहं मोक्षम् अभिलषामि, यदि चाह तस्य भक्तः अस्मि, तर्हि तदर्थमपि चिह्नम् आवश्यकम्। यः भगवता सह सम्बन्धं स्थापितवान्, इतः परं स एव मम आधारः आदियः, स एव मम स्वामी पतियः इति स्वीकृतवान्, यस्य च लक्ष्यं भगवत्प्राप्तिः एव अस्ति, सः मुमुक्षुः इति उच्यते। किन्तु सः मार्गं न जानाति। कथं भगवन्तं प्राप्तुम् इति सः न अवगच्छति। अथ सः एकम् आचार्यम् आश्रयति। श्रीवैष्णव संप्रदाये श्रीरामानुजाचार्याः एव प्रधान आचार्याः। ते सहस्रवर्षेभ्यः पूर्वम् अवसन्। यदि वयं तैः सह सम्बन्धं स्थापयामः तर्हि ते भगवतः समीपे अस्मदर्थं पुरुषकारत्वं निर्वह्य अस्मभ्यं मुक्तिं दापयन्ति। अथ अस्माकं सर्वेषां रामानुजैः सह सम्बन्धः समाश्रयणमाध्यमेन भवितुम् अर्हति। तेषां पुरुषकारत्वबलात् वयं मुक्तिं प्राप्तुं शक्नुमः। रामानुजाचार्याः स्वकाले 74 सिंहासनाधिपतीन् नियुक्तवन्तः। तेषां वंशपरम्परायां बहवः आचार्याः अद्यापि सन्ति। वयं तेषां सकाशात् समाश्रयणविधि प्राप्तुं शक्नुमः। तस्मिन् काले की क्रियते इति पश्यामः। एते एव ते पंच संस्काराः। एक ताप संस्कारः। ताप संस्कारः सः विधि अस्ति यत्र शंखचक्रयोः मुद्रे उष्णीकृत्य स्कन्धयोः समीपे बाहवोः उपरि अंक्येते। अस्य उद्देश्यं शरीरशुद्धिः, अर्थात् एतस्य शरीरस्य भगवतः स्वामे समर्पणम्। शास्त्रेषु अस्य संस्कारस्य महती प्रशंसा कृता अस्ति। अथर्वम्होपनिषदि ब्रह्मसूक्ते ऋग्वेदे पुष्कल संहितायां विष्णु तत्त्वे च उक्तं यत् शंखचक्रधारणं विष्णोः सम्बन्धं प्रकटयति। यमदूताः एतादृशान् जनान् दृष्ट्वा भीताः भवन्ति। यदि एतेषां चिह्नानाम् अपमानं क्रियते तर्हि जगत् विनश्यति। श्रीमन्नारायणस्य महिम्या विष्णुभक्ताः यमलोके कदापि न दृश्यन्ते। महाभारते भीष्मपर्वणि उक्तं यत् सर्वैः चक्रमुद्रा धारणीया, तदा एव आराधनायोग्यता भवति। वराहगरुडपुराणयोः अपि अस्य माहात्म्यं वर्णितम् अस्ति। यदा आचार्यः दक्षिणस्कन्धे तप्तं सुदर्शनचक्रं स्थापयति तदा मन्त्रः पठ्यते। कोटिसूर्यप्रतीकाश सुदर्शन अज्ञाननिमग्नस्य मे विष्णोः मार्गं दर्शय। वामस्कन्धे च पांचजन्य येन स्वनेन पापानि नश्यन्ति। भीष्म संसारसागरे मग्नमा रक्ष। 2 पुण्ड्र संस्कारः। 12 ऊर्ध्वपुण्ड्रः। एषः द्वितीयः संस्कारः। अस्मिन् संस्कारे भगवतः चरणकमलयोः चिह्नत्वेन 12 स्थानेषु तिरुमण ऊर्ध्वपुण्ड्रः धार्यते। अग्रभागे 10 स्थानानि ललाटः, उदरमध्यम, हृदयं, कंठस्य अग्रभागः, उदरस्य दक्षिणभागः, दक्षिणबाहुः, कंठस्य दक्षिणभागः, उदरस्य वामभागः, वामबाहुः, कंठस्य वामभागः। पृष्ठभागे 2 स्थाने कटिपृष्ठं, ग्रीवापृष्ठम्। एवं शरीरस्य 12 स्थानेषु ऊर्ध्वपुण्ड्रः धार्यते। एषः श्वेतमृत्तिक्या ध्रियते। तस्य मध्ये महालक्ष्याः रूपेण रक्तवर्णेन श्रीचूर्णं धार्यते।
अस्य अर्थः इदं कृत्स्नं शरीरं श्रीमन्नारायणाय तस्य दिव्यमहिषे महालक्ष्म्यै च समर्पितम् इति। 3 नाम संस्कारः अस्मिन् संस्कारे आचार्याः भगवतः नाम्ना सह रामानुजदासन् इति कश्चन दास्यनामाभिधानं कुर्वन्ति। 4 मंत्रसंस्कारः रहस्यत्रयोपदेशः अस्मिन् संस्कारे आचार्याः रहस्यत्रयमन्त्रान् शिष्यस्य कर्णे अतिमन्दस्वरेण उपदिशन्ति। अष्टाक्षरी श्रीमन्त्रः भगवान् नारायणः स्वयं बद्रीनाथे नराय उपदिष्टवान्। अह कः मम स्वामी कः इति अयं बोध्यति। द्वयमहामन्त्रः भगवान् क्षीरसागरे श्रीमहालक्ष्म्यै उपदिष्टवान्। एषः शरणागतिप्रकारेण शिक्षयति। चरम श्लोकः श्रीकृष्णः कुरुक्षेत्रे अर्जुनाय दत्तम् अन्तिमम् अभ्यदानम्। एते त्रयः अपि मन्त्राः शरणागतिं प्रतिपाद्यन्ति। 5 याग संस्कारः अस्य अपरं नाम आराधना संस्कारः। भगवतः पूजा कथं करणीया भगवत्तिरुवाराधनं च कथं करणीयम् इति आचार्याः अत्र क्रमेण शिक्षयन्ति। यस्य मोक्षप्राप्तेः इच्छा अस्ति रामानुजाचार्याणा चरण प्राप्तुं च अभिलाषा अस्ति सः कश्चिदपि एतां दीक्षा प्राप्तुं शक्नोति। किन्तु ततः परं जीवनं परिवर्तनीयम्। सात्विकाहार सेवन, भगवते नैवेद्य निवेद्य एव भोजन, असत्य भाषणं कलह परनिंदा च न करणीया। आचार्येषु भक्तिसेव भावं धारयित्वा भगवन्नाम संकीर्तने जीवन समर्पणीयम्। रामानुजकालात् आरभ्य अद्यापि एषा परंपरा अखण्डतया प्रचलति। यदि भवान् समाश्रणं प्राप्तुम् इच्छति तर्हि स्वसमीपस्थं श्रीवैष्णवमठं यथा अहोबिलमठः, आण्डवन आश्रमः, परकालमठः वा सम्पर्कं कर्तुं शक्नोति। तस्य परमात्मनः कृपया शीघ्रमेव भवतः समाश्रयण भाग्यं भवतु। सा इच्छा एव मोक्षमार्गस्य प्रथमः सोपानम्। यदि एतद् चलच्चित्रं भवते अरोचत तर्हि सनातनधर्मस्य दिव्यमहिम्नाय लाइक कुर्वन्तु, सब्स्क्राइब च कुर्वन्तु। धन्योऽस्मि। सर्वं श्रीकृष्णार्पणमस्तु।